नमस्कार। जैसा कि हम जानते हैं, हमारे विश्व में अनेक भाषाएं बोली जाती हैं और हर एक भाषाओं की उत्पत्ति संस्कृत भाषा से हुई है। इसीलिए संस्कृत भाषाओं को भाषाओं की जननी मानते हैं। तो यह कार्यक्रम शाश्वती प्रथम भाग एकादश वर्गाय संस्कृतस्य पाठ्यपुस्तकम के तृतीय पाठ परोपकार्य शतम विभूतय से ली गई है। संस्कृत साहित्य में जातक कथाओं का अपना विशेष महत्व है। ये कथाएं मूलतः पाली में हैं, जिनकी संख्या 547 है। बोधिसत्व के कर्म दिव्य और अद्भुत हैं। उनका जीवन अलौकिक और आदर्श है। इसी से प्रेरणा लेकर आर्यशूर ने जातकमाला ग्रंथ की रचना की। ये ग्रंथ गद्य पद्य मिश्रित संस्कृत में है। प्रस्तुत पाठ इसी ग्रंथ के 15वें जातक मत्स्य जातकम का संक्षेप है। इसमें बताया गया है कि सत्य तपोबल के आधार पर किस प्रकार मत्स्याधिपति के रूप में बोधिसत्व अपने साथी मत्स्यों की प्राण रक्षा करने में समर्थ होते हैं। वस्तुतः सत्व गुण से परिपूर्ण आचरण देवताओं को भी वश में कर सकता है। आइए देखते हैं इसका प्रथम भाग। इसे सरल संस्कृत भाषा में समझाने के लिए हमारे साथ उपस्थित हैं डॉक्टर गौतम महाराणा। रत्नाकराधौतपदां हिमालय किरीटिनीं ब्रह्मराजर्षि रत्नाढ्यां वंदे भारत मातरम वंदे भारत मातरम। सुप्रभातम। उपविशन्तु सर्वे। पूर्वं वयं बहु अनेके विषयान् पठितवन्तः। अद्य वयं कथा विषये पठामः। भवन्तः जानन्ति भाषाणाम् अनेकानि रूपाणि सन्ति। तत्र कथा एक विशेषं रूपं भवति। कथा श्रोतुं सर्वेषां श्रद्धा अस्ति, मनसि आग्रह अस्ति। बाल्यकाले शिशवः कथां श्रोतुं नित्यम् इच्छन्ति। पितामही कथां कथयति, पितामहः कथां कथयति। एवं प्रकारेण शिशवः कथां शृण्वन्ति, निद्रां यान्ति। तथैव कथा विषये सर्वत्र शिशूनां प्रायेण आदरः दृश्यते। भारतवर्षे याः भाषाः सन्ति तत्र सर्वासु भाषासु कथाः विद्यन्ते। कथा श्रुत्वा सर्वे आनन्दिताः भवन्ति। अद्य वयं यस्मिन् विषये आलोचयामः विषयः भवति परोपकाराय शतां विभूतय। शताम् इति पदस्य कः अर्थः? सज्जनानां। सज्जनानां विभूतयः, सज्जनानां शक्ति, सज्जनानां प्रतिष्ठा, सज्जनानां समृद्धि, सज्जनानां यत् कल्याणं सर्वं भवति परोपकाराय। परस्य उपकारः तस्मै परोपकाराय। परः कः? यः निजस्य न भवति सः परः भवति। अर्थात यः अस्माकं अपकारं करोति सः एव परः। तर्हि अपकारिणः जनस्य यदि वयम् उपकारं कुर्मः तर्हि सः परोपकार इति अहं चिन्तयामि। एकः श्लोकः अस्ति, परोपकाराय फलन्ति वृक्षाः। वृक्षाः किमर्थं फलन्ति? फलदानं कुर्वन्ति परोपकाराय। जनाः किं कुर्वन्ति? वृक्षस्य छेदनं कुर्वन्ति, पत्राणि छिन्नन्ति, फलानि आनयन्ति। वृक्षस्य छेदनं कृत्वा वृक्षं प्रति बहु कष्टं तत्र कारयन्ति। तर्हि वृक्षः
तथापि रुष्टः न भवति, क्रुद्धः न भवति। परोपकाराय फलं ददाति, ज तस्य अहितं करोति तस्य कृते फलं प्रयच्छति। परोपकाराय वहन्ति नद्यः, नद्यः यः प्रवहन्ति जलं पर उपकाराय प्रयच्छन्ति, परोपकाराय। परोपकाराय दुहन्ति गावः, धेनवः दुग्धदानं कुर्वन्ति परोपकाराय। धेनोः दुग्धं कस्य कृते? वत्सस्य कृते। परन्तु वयं कुर्मः किञ्चित्, वयं किं कुर्मः? वयं किञ्चित् खाद्यं प्रयच्छामः, तस्याः दुग्धं नयामः, स्वयं पिबामः। वत्सस्य कृते तत्र दुग्धं न तिष्ठति, तर्हि वयं पररूपेण तत्र परिचिताः भवामः। तथापि धेनुः अस्माकं कृते दुग्धं ददाति, परोपकाराय दुहन्ति गावः। परोपकाराय सतां जीवनं, सज्जनानां जीवनं परोपकाराय भवति। अतः परोपकाराय सतां विभूतयः, सज्जनानां सकला शक्तिः, सकला प्रतिष्ठा, सकलं कल्याणं सर्वं परस्य उपकाराय एव भवति इति परोपकाराय सतां विभूतयः इति विषयः। भवन्तः जानन्ति, एका कथा अस्ति जातककथा। जातककथा पाली भाषया लिखिता अस्ति। तद् जातककथानां संख्या भवति 47 547 547। बोधिसत्वस्य कर्म दिव्यमासीत्। बोधिसत्व सर्वस्मिन् जीवने तस्य दिव्यं कर्म, अद्भुतं जीवनं सर्वेषां समक्षं प्रदर्शितवान्। तत्र जातकमाला इति यत् कथाग्रन्थः अस्ति, तस्य कथाग्रन्थस्य लेखक भवति आर्यशूर, अर्थात् आर्यशूर जातकमाला ग्रन्थं रचितवान्। जातकमाला कथा केवलं गद्यरूपेण न रचितं, तत्र गद्यमस्ति पद्यमस्ति। गद्य पद्य मिश्रितं ग्रन्थः भवति जातकमाला। 15 जातक इति मत्स्य जातक, 15 जातकेषु मत्स्य जातकम् इति एका कथा अस्ति। तत्र संक्षिप्तं रूपं भवति परोपकाराय सतां विभूतयः। तपोबलेन मत्स्याधिपति बोधिसत्व एकस्मिन् जीवने बोधिसत्व मत्स्यरूपेण जन्म नीतवान्। किं कृतवान्? मत्स्य कुत्र तिष्ठति? सरोवरे तिष्ठति, नद्यां तिष्ठति, सागरे तिष्ठति। एषा महामत्स्य बोधिसत्व जब महात्मा भवति तत् सामान्य शरीरे न प्रविशति, स यस्मिन् शरीरे प्रविशति यथा कार्यं करोति सः महापुरुषः इति जना विचारयन्ति, जनानां ज्ञानं भवति। एषः बोधिसत्व एकस्मिन् सरोवरे तत्र महामत्स्यरूपेण अतिष्ठत्। सरोवरं परितः सुन्दरः परिवेशः अस्ति। सरोवरे नीलोत्पलं विकसति, स्वच्छं जलमस्ति। तत्र सरोवरं परितः वृक्षाः सन्ति। वृक्षस्य उपरि अनेके विहगाः निवसन्ति। एवं प्रकारेण सरोवरस्य परिसरः अस्ति। अर्थात् महात्मानः यत्र तिष्ठन्ति परिवेशः अपि शोभनं भवति, महान् भवति। अतः बोधिसत्व यस्मिन् सरोवरे जातः तत्र एवं प्रकारेण परिवेशः अस्ति, अतीव सुन्दर परिवेशः। भवन्तः जानन्ति, तपोबलेन भगवान् अपि वशीभूतः भवति। तपोबलम् उत्कृष्टं बलं। देवापि वशीभूताः भवन्ति। तद् बोधिसत्व मत्स्यरूपेण जातः, सरोवरे तिष्ठति, नीलोत्पलं विकसति, चक्रवाकाः, वायसाः आदि अनेक विहंगाः तत्रापि निवसन्ति, समीपेषु वृक्षेषु निवसन्ति। तो आज हमने देखा परोपकाराय सतां विभूतयः का पहला भाग। इसका दूसरा भाग देखने के लिए हम फिर मिलेंगे अगले अध्याय में। तब तक के लिए आज्ञा लेते हैं। नमस्कार।